दाये नमः इन्द्रियवाये नमः विश्वमात्रे नमः चन्द्रसूर्याकुलेशनाये नमः गुणद्रव्यवेदकाये नमः दुर्गाये नमः त्रिपुरादेव्ये नमः सिंहासनस्थाये नमः शक्तिसुरेश्वर्ये नमः परब्रह्मण्ये नमः अयरूपाये नमः भागिष्ठाये नमः आगाधरूपिण्ये नमः डमरुगदारिण्ये नमः खड्गदारिण्ये नमः कमलदारिण्ये नमः मुसलदारिण्ये नमः सत्यरूपाये नमः अनुरूपाये नमः बहुरूपाये नमः दवस्ये नमः कालभाशक्त्ये नमः षोडशकलारूपाये नमः गान्ताये नमः क्रीलेगाये नमः नन्द्याध्याय